सहस्राक्षसदे निचेर्यकल्याणां मुखाशिवोन शुमना भव ओं नृण अस्मिन्नृण परस्मृतियलोकनृणास्याम ये देवयानावतपुत्र्यान् सर्वान्वदो आण्डुनाक्षयाम अन्डुना अस्मिन्नृण परस्मृतियलोकनृणास्याम ये देवयानावतपुत्र्यान् सर्वान्वदो आण्डुनाक्षयाम विद्यन्दनर्कवद्यन विचल्यो भाणवागम्बद अनेजन्नस्त्येव आभरश्चरसङ्गतेः ओमण्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम अन्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम या ते हेतुर्मे दृष्टम हस्ते भवोवदे धनुः तयास्मान् विश्वतस्त्वमयज्ञः परिपूज ओमण्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम अन्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम नमस्ते स्वायुधाय अनाथदाय धृष्णवे उभाभ्यां तदे नमो बाहुभ्यां तवधन्वने ओमण्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम ओमण्डुण अस्मिन्नण्डुण परस्मृतियलोकेऽण्डुनास्याम ये देवयान उतपुत्र्यान् सर्वान्वद आण्डुनाक्षयाम ओं वरधेदन्वन एतदस्मान् वृणक्त विस्मतः अथो यजस्तवारे अस्मिन्नदेहिदं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निघाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।